अष्टाध्यायी सूत्रपाठः। ॐ विश्वानि देवसवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव। अथ शब्दानुशासनम्। अथ शब्दानुशासनम्। अ ए उण रिल रिक ए ओंग ऐ औच हय वरट लण यमगणनम् झभै घढ़धश जबगडदश खफ छठथ चटतव कपै शशसर हल इति प्रत्याहार सूत्राणि। अथ प्रथमोऽध्यायः। प्रथमः पादः। वृद्धिरादैच् अदेङ्गुणः इको गुणवृद्धि न धातुलोप आर्धधातुके इंगिति च दीधिवे वीटाम् हलोनन्तराः संयोगः मुखनासिकावचनोनुनासिकः तुल्यास्य प्रयत्नं सवर्णम् नाज्झलौ ईदुदे द्विवचनं प्रगृह्यम् अदसोमात् शे निपात एका जनांग ओत संबुद्धौ शाकल्यस्येतावनार्षे उया ईदूतौ च सप्तम्यर्थे दाधाग्वदाप् आद्यन्तवदेकस्मिन् तरप्तमपौघः बहुगणवतुडति संख्या श्नान्ताषट् डति च तक्तवतो निष्ठा सर्वादीनि सर्वनामानि विभाषादिक् समासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे द्वन्द्वे च विभाषाजसि प्रथमचरमतयाल्पार्धकतिपयनेमाश्च पूर्वपरावरदक्षिणोत्तरापराधरानि व्यवस्थायाम संज्ञायाम्
पूर्वपरावरदक्षिणोत्तरापराधराणे व्यवस्थायाम संज्ञायां स्वमज्ञातिधनाख्यायाम् स्वमज्ञातिधनाख्यायाम् अन्तरं बहिर्योगोपसंज्ञानयोः बहिर्योगोपसंज्ञानयोः स्वरादिनिपातमव्ययम् स्वरादिनिपातमव्ययम् तद्धितश्चा सर्वविभक्तिः तद्धितश्च कृण्मेजन्तः त्वातोऽसुङ्कसुनः अव्ययीभावश्च श्रीसर्वनामस्थानम् सुडनपुंसकस्य नवेति विभाषा इज्ञनः सम्प्रसारणम् आद्यन्तौ टकितौ मिदचोन्त्यात्परः ए च इघ्रस्वादेशे षष्ठी स्थाने योगा स्थानेन्तरतमः पुरण्ड्रपरः अलोन्त्यस्य ङिच्च आदेः परस्य अनेकाल्शित् सर्वस्य स्थानिवदादेशो नल्विधौ अचः परस्मिन् पूर्वविधौ न पदान्तद्विर्वचनवरे यलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु विर्वचने चे अदर्शनं लोपः प्रत्ययस्य लुक्ष्लुलुपः प्रत्ययलोपे प्रत्ययलक्षणम् न लुमताङ्गस्य अचोन्त्यादिति अलोन्त्यात् पूर्व उपधा तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य स्वं रूपं शब्दस्याशब्दसंज्ञा अणुदित्सवर्णस्य च प्रत्ययः तपरस्तत्कालस्य आदिरन्त्येन सहेत येन विधिस्तदन्तस्य वृद्धिर्यस्याचामादिस्तद्वृद्धम् यदादीनि च एङ् प्राचां देशे